अथ श्री आञ्जनेय स्तोत्रम्। महेश्वर उवाच शृणुदेवि प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं तप्तकाञ्चन संकाशं नानारत्नविभूषितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रासादभञ्जनम् अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम् त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृतटङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन्नरो नित्यं सर्वपापः प्रमोच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। महेश्वर उवाच शृणुदेवि प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं तप्तकाञ्चन संकाशं नानारत्नविभूषितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं
तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रासादभञ्जनम् अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम् त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृतटङ्कं नमाम्यहम् सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन्नरो नित्यं सर्वपापः प्रमोच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। महेश्वर उवाच शृणुदेवि प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रासादभञ्जनम् अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम् त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृतटङ्कं नमाम्यहम् सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन्नरो नित्यं सर्वपापः प्रमोच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। महेश्वर उवाच शृणुदेवि प्रवक्ष्यामि स्तोत्रं सर्वभयापहं
सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रासादभञ्जनम् अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम् त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृतटङ्कं नमाम्यहम् सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन्नरो नित्यं सर्वपापः प्रमोच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। महेश्वर उवाच शृणु देवि प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम्
अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रासादभञ्जनम् अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृतटङ्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन्नरो नित्यं सर्वपापः प्रमोच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करः पातो भालं छायासुतोऽवतो कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतो रविनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्षाम्येतां पठेन्नित्यं सौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तो शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशिमरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रोक्षदयिता त्रयोदशि तिथिप्रियः तिथात्मा तिथिगणो
नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासु तस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमोच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रबान्धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करः पातो भालं छायासुतोऽवतो कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतो रविनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्षाम्येतां पठेन्नित्यं सौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तो शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः
ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रोक्षदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासु तस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमोच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रबान्धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करः पातो भालं छायासुतोऽवतो कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतो रविनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्षाम्येतां पठेन्नित्यं सौरिर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तो शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशिमरुत्कुबेरश्च ईशानः सुर आत्मभूः
विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रोक्षदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशाशु च गते सौरे तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमोच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रबान्धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करः पातो भालं छायासुतोऽवतो कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतो रविनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्षाम्येतां पठेन्नित्यं सौरिर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तो शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः
मंदो मंदगतिः खंजो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशिमरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रोक्षदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमोच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रबान्धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करः पातो भालं छायासुतोऽवतो कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतो रविनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्षाम्येतां पठेन्नित्यं सौरिर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः
शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तो शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशिमरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रोक्षदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमोच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रबान्धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करः पातो भालं छायासुतोऽवतो कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो सौरिर्मे हृदयं पातो
नाभिं शनैश्चरोवतु ग्रहराजः कटिं पातो सर्वतो रविनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्षाम्येतां पठेन्नित्यं सौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तो शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशिमरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रोक्षदयिता त्रयोदशि तिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमोच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रबान्धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः
धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करः पातो भालं छायासुतोऽवतो कोटराक्षो दृशौ पातो शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतो रविनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्षाम्येतां पठेन्नित्यं सौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तो शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशिमरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रोक्षदयिता त्रयोदशि तिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमोच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात्
रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रबान्धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा श्रीभविष्यपुराणे शनैश्चरैस्तवराजस्तोत्रम् श्रीशनैश्चरार्पणमस्तु।